नमामि श्री वेंकटेशं सर्वानिष्टनिवारकं सर्वाभीष्टप्रदं श्रीशं रामार्याभीष्टदैवतं यत्कृपा कारुण्यबलात् श्रीमध्वशास्त्रं भाति मया अस्तु एषा भक्तियुक्ता रामाचार्य गुरुपादयोः सेवा। नमो भगवते तस्मै सर्वतः परमायते सर्वप्राणिहृदिस्थाय वामनाय नमो नमः। पूर्वतन उपन्यासे ज्ञानिनः चरमदेहात् निष्क्रमणे अवश्यं पूर्वं ध्येयं मार्गं ज्ञातवन्तः स्म। अथ द्वितीयाध्यायस्य तृतीयावल्यां 17 मन्त्रः। अयं मन्त्रः अनन्यप्रोक्ते गतिरत्र नास्ति इत्यादिना उक्तं सर्वथा जीवेश्वरभेदज्ञानमेव मोक्षसाधनं भवति इति उपसंहरति। अयं मन्त्रः गद्यवाची अतो न छन्दोन्वेषणं वर्तते। श्रुतिमन्त्रः अस्ति अंगुष्ठमात्रः पुरुषोऽन्तरात्मा सदा जनानां हृदये सन्निविष्टः तं स्वात् शरीरात् प्रहृयेत् मुञ्जादिवेशीकां धैर्येण तं विद्यात् शुक्रम् अमृतं तं विद्यात् शुक्रम् अमृतम् इति। अनन्यप्रोक्ते गतिरत्र नास्ति इत्यादौ निरूपित भेदज्ञानम् एव अपवर्गसाधनम् इत्याह अंगुष्ठमात्रः इति। अंगुष्ठमात्रः पुरुषोऽन्तरात्मा सदा जनानां हृदये सन्निविष्टः। अंगुष्ठमात्रः जीवांगुष्ठमितो देहांगुष्ठमितो वा पुरुषः विष्णुः। अंतरात्मा अंतर्व्याप्तः इति अंतःप्रेरक इति वा। जनानां मानुषादिचेतनानां हृदये सदा सम्यक् सन्निविष्टः सुखेन एव निविष्टः स्थितः। अंगुष्ठमात्रः पुरुषोऽन्तरात्मा यदा सदा जनानां हृदये सन्निविष्टः तं स्वात् शरीरात् प्रहृयेत्। तं स्वात् शरीरात् इति श्रुतिवाक्यस्य तं जीवं देहात् भेदेन विजानीयात् इति अन्यथा प्रतीति निवारयन् भाष्ये स्मृतिप्रमाणेन व्याख्याति श्रीमदाचार्यः। शरीरभूतो विष्णोस्तु जीवस्तद्वशगो यतः कृतश्च तेनैव विजानीयात् पृथक् ततः। स्वाख्यात् शरीरात् जीवात्तु प्रहृयेत् विष्णुमव्ययम् इति च। विष्णोः भिन्नदेह अभावात् विष्णुभिन्नो जीवः कथं शरीरभूतः इत्यतः उक्तं तद्वशगः इति। प्रसिद्ध शरीरवत् तद्वशगत्वात् अधिष्ठानत्व गुणयोगेन एव जीवः
शरीरशब्दोक्तः इति भावः। तेन ततो जीवात् पृथक् विजानीयात् इति भावः। कथम् इदम् आकूतम् इत्यतः तत्व्याचष्टे स्वाख्यात् शरीरात् जीवात् तु विष्णुमव्ययं प्ररुहेत् इति। प्ररुहेत् इत्यस्य पृथक् करणार्थत्वात् अनादितः पृथक्भूतस्य इदानीं पृथक्करणम् अयोगात् पृथक् विजानीयात् इत्युक्तम् इति भावः। जीवस्य शरीरतया भगवत् अधिष्ठितत्वं च कुतः येन तयोः भेदं प्रतीमः इत्यतः श्रुतिं च उदाहरति। यस्यात्मा शरीरं या आत्मानमन्तरो यमयति इति च। आत्मा जीवः य आत्मनि तिष्ठन् इति पूर्ववाक्यम् अपि उदाहर्तव्यम्। अत्र एका शंका मनसि आयाति। अथापि तं स्वात् शरीरात् प्ररुहेत् इत्यत्र शरीरात् जीवस्य एव भेदः उच्यते, न जीवात् भगवतः तत् ज्ञापक अभावात् इति। अतः अत्र भाष्ये युक्तिञ्च आह। जनानां हृदये इत्युक्तत्वाच्च जीवात् पृथक् हरिः इति सिद्धम् इति। पूर्ववाक्ये जनानां हृदये सन्निविष्टः इति जनशब्दवाच्य जीवेभ्यः तत् हृदय सन्निविष्टस्य भगवत् एव भेदस्य उक्तत्वात् अत्रापि जीवात् पृथक् हरिः इत्येव उच्यते, न तु प्रसिद्धशरीरात् जीवः पृथक् इति। अत्र अपरम् एका शंका मनसि उद्भावयति। अत्र जीवस्यैव शरीरात् भेदः उच्यते, भगवतः अंगुष्ठमात्रत्व अभावात् इति। अतः अत्र प्रमाणम् आह। देहांगुष्ठमितो देहे जीवांगुष्ठमितो हृदे जीवस्य सतु विज्ञेयो जीवात् भेदेन मुक्तये इति च। देहे हृदि इति संबंधः, जीवस्य हृदि इति अन्वयः। अस्तु अस्मिन् वाक्ये भगवत् एव भेदः अभिधीयते इति, किन्तु स्वात् शरीरात् इत्युक्त संसारि शरीरात् एव, न तु जीवात् किं न स्यात्। शरीर शब्दस्य शरीरे मुख्यत्वात् जीवे गौणत्वात्। नहि मुख्ये संभवति अमुख्यार्थ अंगीकारे कारणम् अस्ति इति। अतः शंकां निवारयन् स्पष्टीकरोति भाष्ये। संसारि शरीरेण अभेदो वादिना केनापि न अंगीकृतः। सत्यं शरीर शब्दः शरीरे मुख्यः, तथापि अत्र तत् अनंगीकारो युक्तः। संसारि शरीरेण भगवतो अभेदस्य केनापि वादिना अनंगीकृतत्वेन
तद्भेद प्रतिपादनस्य अप्रसक्त प्रतिषेधत्व आपातात् तो मुख्यार्थग्रहणे बाधक सद्भावात् अमुख्यार्थ अंगीकारो युक्तः इति भावः। वादिना अनंगीकृतोपि भगवतः संसारि शरीर अभेदो लोकसिद्धो भवति एव। जीवे तावत् भगवत् असाधारण धर्मस्य स्वातन्त्र्यादेः अध्यास अस्ति। एवंच भगवतः संसारि शरीर अभेदो लोकभ्रांति सिद्धः। तम स्वात् शरीरात् इति श्रुत्या निषिध्यते इति किं न स्यात् इति। अतः भाष्ये आह न च लोक सिद्धः इति, न च भगवतः संसारि शरीर अभेदः लोक सिद्धः। कुतः इत्यतः आह जनानाम् इति भेदात् न जीवः अंगुष्ठमात्रः इति। सत्यम् अस्तु भगवतः संसारि शरीर अभेदो लोकसिद्धः, तथापि न असौ अत्र निषिध्यते। जनानां हृदये इति पूर्ववाक्ये एव भगवतो हृद्गतत्व उक्त्या संसारि शरीर भेदस्य उक्तत्वेन तत् निषेधस्य जातत्वात् अत्रापि तत् निषेधे पुनरुक्त्य आपातात् इति भावः। अभ्युपेत्य च इदम् उदितम्। जीवे भगवद्धर्म स्वातंत्र्यादि अध्यास सद्भावेपि शरीर अभेद अध्यास अभावस्य अन्यत्र उक्तत्वेन भगवती संसारि शरीर अभेदस्य लोकसिद्धत्व अभावात् इति मंतव्यम्। किंच तं स्वात् इति शब्देन पूर्वार्थ प्रकृतस्यैव परामर्शात् न च पूर्वार्थ प्रकृतो जीवः तत्र अंगुष्ठमात्रः इति अंगुष्ठमात्रत्वमुक्तेः। न च जीवे तत् युक्तं तस्य अणुपरिमाणत्वेन देहांगुष्ठमितत्वस्य स्वांगुष्ठमितत्वस्य वा मतमितत्वस्य च असंभवात्। बालाग्र शतभागस्य शतधा भेदितस्य च भागो जीवः इति ज्ञेयः स च आनन्त्याय कल्पते इति श्रुतेः। तथा च सर्वगतस्यापि विष्णोः अंगुष्ठमात्रत्वम् उपपादितं सूत्रकारः प्रथमाध्याये तृतीयपादे पंचविंशति सूत्रे ओम वृत्त्यपेक्षया तु मनुष्याधिकारत्वात् ओम इति। अतो तं स्वात् शरीरात् इति वाक्य व्याख्यानम् उपसंहरते भाष्ये। अतो विष्णोः जीवात् भेदः उक्तः इति। उक्तरीत्या तं स्वात् इत्यत्र अर्थान्तरस्य असंभवात् इत्यर्थः। अतो तं स्वात् शरीरात् प्ररुहेत् मुञ्जादिवेशीकां धैर्येण
इति श्रुतिवाक्यस्य इदम् अर्थम् उक्तं भवति। तं विष्णुं स्वात् स्वाख्यात् शरीरात् भगवत् वशत्वादिना शरीररूपात् जीवात् धैर्येण प्रमाणाभास अचलितबुद्ध्या धीरभावेन सूक्ष्मदृष्ट्या वा प्रहृहेत् पृथक् जानीयात् विवेचयेत् भेदेन जानीयात् इति यावत्। किम् इव इत्युच्यते मुञ्जादिवेशीकां मुञ्जापदेन मौञ्जीधारणार्थं क्रियमाणं रज्जुसाधनतृणविशेषः मुञ्जात् मुञ्जपुञ्ज मध्यात् ईशिकाख्य विजातीय तृणविशेषम् इव इति। तं स्वात् शरीरात् प्रहृयेत् मुञ्जादिवेशीकां धैर्येण। अंगुष्ठमात्रः पुरुषोऽन्तरात्मा इत्यत्र मुमुक्षश्चेत् भगवत् उक्तान् शोकरहितत्वादि अभावगुणान् मुक्तामुक्तप्रेरकत्वादि भावगुणांश्च जानीयात् इत्युक्तम् अर्थम् उपलक्षणत्वेन अवधारयन् उपसंहरति वेदपुरुषः तं विद्यात् शुक्रम् इति। तं जीवात् भिन्नं शुक्रं शोकादिदोषवर्जितम् अमृतं नित्यमुक्तम् अनादि अनन्तकालं संपूर्णं स्वरूपानंद अनुभववन्तम् इति यावत्। तादृश अनुभवस्यैव मुक्तिशब्दार्थत्वात् विद्यात् जानीयात्। तं विद्यात् शुक्रम् अमृतम्। अध्यायान्ते द्विरुक्तिः स्यात् वेदे वा वैदिकेऽपि वा विचारो यत्र सज्जेत पूर्वोक्तस्य अवधारणे इति वचनात् सर्वाध्यायार्थ अवधारणार्था अध्यायान्ते द्विरुक्तिः। तं विद्यात् शुक्रम् अमृतम् तं विद्यात् शुक्रम् अमृतम् इति। अंगुष्ठमात्रः पुरुषोऽन्तरात्मा सदा जनानां हृदये सन्निविष्टः तं स्वात् शरीरात् प्रहृयेत् मुञ्जादिवेशीकां धैर्येण तं विद्यात् शुक्रम् अमृतं तं विद्यात् शुक्रम् अमृतम् इति। अथ द्वितीयाध्यायस्य तृतीयावल्याम् अन्तिमः मन्त्रः। अत्र एवं मृत्युप्रोक्तां नचिकेतसा ब्रह्मविद्याम् अनूद्य तन्निष्ठस्य फलं प्रतिपादयते वेदपुरुषः। अयं मन्त्रः 44 अक्षराण्योपेत त्रिष्टुपछन्दोबद्धः। श्रुतिमन्त्रः अस्ति मृत्युप्रोक्तां नाचिकेतोऽथ लब्ध्वा विद्यामेतां योगविधिं च कृत्स्नम् ब्रह्मप्राप्तो विरजोऽभूत् विमृत्युः अन्योप्येवं व्यो विदध्यात्ममेव। एवं वेदपुरुषः
नचिकेतसे मृत्युप्रोक्तां ब्रह्मविद्याम् अनूद्य तन्निष्ठावतः तस्य फलम् आह मृत्युप्रोक्तां नाचिकेतोऽथ लब्ध्वा विद्यामेतां योगविधिं च कृत्स्नम् ब्रह्म प्राप्तो विरजोऽभूत् विमृत्युः। अथ नाचिकेतः मृत्युप्रोक्ताम् एतां विद्यां कृत्स्नम् इंद्रियधारणादिरूप योगविधिं च लब्ध्वा अनुष्ठाय विरजः निष्पापः सन् ब्रह्म प्राप्तो भवति प्राप्नोति विमृत्युः अपगत मृत्युः अमृतः अभूत्। मृत्युप्रोक्तां नाचिकेतोऽथ लब्ध्वा विद्यामेतां योगविधिं च कृत्स्नम् ब्रह्म प्राप्तो विरजोऽभूत् विमृत्युः। अन्योप्येवं यो विदध्यात्ममेव अन्यः अपि यः अधिकारी अध्यात्मम् अधिकात्म भगवत्स्वरूपं पूर्वोक्त प्रकारेण वित् सः अपि एवमेव ब्रह्म प्राप्तो विरजो विमृत्युः भविष्यति इत्यर्थः। अन्योप्येवं यो विदध्यात्ममेव मृत्युप्रोक्तां नाचिकेतोऽथ लब्ध्वा विद्यामेतां योगविधिं च कृत्स्नम् ब्रह्म प्राप्तो विरजोऽभूत् विमृत्युः। अन्योप्येवं यो विदध्यात्ममेव इति द्वितीयाध्यायस्य तृतीयावल्ली इति श्री काटकोपनिषत् समाप्ता। भाष्ये उपनिषत् प्रतिपादित अर्थम् उपसंहरते। अतो सर्वोत्तमो विष्णुः इति सिद्धम् इति। अतः प्राधान्येन अग्निष्टोम पूज्यत्वात् मुक्तामुक्तनियामकत्वात् जगत् सृष्ट्यादिकर्तृत्वात् शोकादि सकल दोषराहित्यात् विष्णुः एव सर्वोत्तमः इति सिद्धम् इत्यर्थः। एवं यत्प्रसादात् यत्प्रीत्यै च इदं भाष्यम् उपक्रम्य समापितवान् तमेव भगवन्तम् अन्तेपि स्तुतिनतिभ्यां प्रीणयति भगवान् आचार्यः। नमो भगवते तस्मै विष्णवे प्रभविष्णवे यस्याहमाप्त आप्तेभ्यो व्योम आप्ततमः सदा यस्य अहम् आप्तेभ्यः आप्तः यः मम आप्ततमः सदा प्रभविष्णवे प्रभवशीलाय इति अशेषम् अतिमङ्गलं भगवते विष्णवे तस्मै नमः इति। नमो भगवते तस्मै विष्णवे प्रभविष्णवे यस्याहमाप्त आप्तेभ्यो व्योम आप्ततमः सदा इति श्रीमदानंदतीर्थ भगवत्पादाचार्य विरचितं श्री काटकोपनिषद भाष्यं समाप्तम्। तदेतत् सर्वं
प्रातस्मरणीय श्रीवेङ्कटरमणाचार्याणान्ते वासिनां श्रीरामाचार्यगुरूणां परमानुग्रहेण स्वबुद्धिशुद्धिपर सम्पादितं मया अस्तु एषा भक्तियुक्ता गुरुपादयोः सेवा अस्तु एषा भक्तियुक्ता गुरुपादयोः सेवा श्रीकृष्णार्पणमस्तु।